श्री आदित्य स्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णु विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायु दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णु विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो
रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर् भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर् भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः
जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सोक्षात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां
सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भामः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायु दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च
सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तोति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रु कुष्ठ विनाशनः चराचरात्मा मैत्रेयो मितो विष्णु विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तोति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः
भूता श्रियो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तोति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायु दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूता श्रियो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वा नदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तोति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायु दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन्
जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगतष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसो वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूता श्रियो ग्रहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकासो भास्वानदिति नंदनः ध्वान्तेप्सिंगः सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिर्तरणिर् भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धवन्तरिर्व्याधिहर्ता दद्रु कुष्ठ विनाशनः चराचरात्मा मैत्रेयो मितो विष्णु विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्युक्तो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायु दीर्घं च नीरुजम् इति श्री आदित्य स्तोत्रम् सम्पूर्णम्।